नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। भारतराष्ट्रस्य प्रथम हाइड्रोजन अधिष्ठित रेलयानस्य परीक्षणधावनं सविजयं पूर्तीकृतम् अस्ति। जिंद सोनिपत् रथ्यायां कृतपरीक्षणधावने यानस्य विच्छेदसंविधानं सुस्थिरतां च अभियन्तारः सुसूक्ष्मं निरीक्षितवन्तः। डीजल तैलं विरुद्ध्य हाइड्रोजन अधिष्ठित इंधनकोशान् उपयुज्य प्रवर्तमानस्य यानस्य विशेषता च कार्बन इति अत्यन्तं मारकदोषकरवातकं न बहिर्गमयति इत्येव। हाइड्रोजन ऑक्सीजन वातकयोः मितः रासप्रवर्तनद्वारा वैद्युतिम् उत्पाद्य उत्पादकोल्पन्नरूपेण जलबाष्पं विसृज्य प्रवर्तनमाना नूतन सांकेतिक विद्या एव यानेस्मिन् परीक्षते। अभिनन्दनानि। गुरुवायूर श्रीकृष्ण मन्दिरम् अत्यपूर्व विवाह वेदिकारूपेण श्रद्धाम् आकर्षति। अतीत मे मासे 24 दम्पत्यः देवालय अङ्गणमागत्य पुनर्विवाहं कृतवन्तः आसन्। स्पोर्ट मैरेज इति अस्य नामकरणं कृतं च अस्ति। गुरुवायूर दर्शनार्थम् आगताः दम्पत्यः तेषां पूर्वकाल आग्रहपूर्तीकरणार्थम् अत्र भगवतः कृष्णस्य सन्निधौ आगत्य पुनः विवाहमङ्गलकर्म कुर्वन्ति इति अस्य विशेषता। विवाहवार्षिकम् अतिक्रान्तौ दम्पती महारोगात् गुरुवायूरपुरेशस्य अनुग्रहात् रक्षां प्राप्ताः दम्पत्यः च पुनर्विवाहार्थमत्र गुरुवायूरपुरेश मन्दिरौ आगच्छन्ति। पुनः विवाहमङ्गलकर्म कुर्वन्ति च। धन्यवादः।